ॐ अस्य श्रीविष्णोर्नाम सहस्रस्तोत्रस्य श्रीमहादेवऋषिः अनुष्टुप्छन्दः परमात्मा देवता ह्रीं बीजं श्रीं शक्तिः क्लीं कीलकं चतुर्वर्गधर्मार्थकाममोक्षार्थे जपे विनियोगः। ॐ वासुदेवाय विद्महे महाहंसाय धीमहि तन्नो विष्णुः प्रचोदयात्। अङ्गन्यासकरन्यासविधिपूर्वं यदा पठेत् तत्फलं कोटिगुणितं भवत्येव न संशयः। श्रीवासुदेवः परं ब्रह्मेति हृदयं मूलप्रकृतिरिति शिरः महावराह इति शिखा सूर्यवंशध्वज इति कवचं ब्रह्मादिकाम्यलालित्य जगदाश्चर्यशैशवम् इति नेत्रं पार्थार्थखण्डिताशेष इत्यस्त्रं नमो नारायणायेति न्यासं सर्वत्र कारयेत्। ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धशुद्धसत्त्वाय महाहंसाय धीमहि तन्नो देवः प्रचोदयात्। क्लीं कृष्णाय विद्महे ह्रीं रामाय धीमहि तन्नो देवः प्रचोदयात्। शं नृसिंहाय विद्महे श्रीकण्ठाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ वासुदेवाय विद्महे देवकीसुताय धीमहि तन्नः कृष्णः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय नमः स्वाहा इति मन्त्रं समुच्चार्य यजेद्वा विष्णुमव्ययं श्रीनिवासं जगन्नाथं ततः स्तोत्रं पठेत् सुधीः। ॐ वासुदेवः परं ब्रह्म परमात्मा परात्परः परं धाम परं ज्योतिः परं तत्त्वं परं पदं परः शिवः परो ध्येयः परं ज्ञानं परागतिः परमार्थः परश्रेष्ठः परानन्दः परोदयः परोव्यक्तात् परं व्योम परमर्दिः परेश्वरः निरामयो निर्विकारो निर्विकल्पो निराश्रयः निरञ्जनो निरालम्बो निर्लेपो निरवग्रहः निर्गुणो निष्कलोऽनन्तो अभयो चिन्त्योऽचलोञ्चितः अतीन्द्रियो अमितोऽपारो नित्यो अनीहोऽव्ययोक्षयः सर्वज्ञः सर्वगः सर्वः सर्वदः सर्वभावनः सर्वशास्ता सर्वसाक्षी पूज्यः सर्वस्य सर्वदृक् सर्वशक्तिः सर्वसारः सर्वात्मा सर्वतोमुखः सर्ववासः सर्वरूपः सर्वादिः सर्वदुःखः सर्वार्थः सर्वतो भद्रः सर्वकारणकारणं सर्वातिशयितः सर्वाध्यक्षः सर्वेश्वरेश्वरः षड्विंशको महाविष्णुः महागुह्यो महाविभुः नित्योदितो नित्ययुक्तो नित्यानन्दः सनातनः मायापतिर्योगपतिः कैवल्यपतिरात्मभूः जन्ममृत्युजरातीतः कालातीतो भवातिगः पूर्णः सत्यः शुद्धबुद्धस्वरूपो नित्यचिन्मयः योगप्रियो योगगम्यो भवबन्धैकमोचकः पुराणपुरुषः प्रत्यक् चैतन्यः पुरुषोत्तमः
वेदान्तवेद्यो दुर्ज्ञेयस्तापत्रयविवर्जितः ब्रह्मविद्याश्रयो नगः स्वप्रकाशः स्वयं प्रभुः सर्वोपाय उदासीनः प्रणवार्तः सर्वतः समः सर्वानवद्यो दुष्प्राप्यस्तुरीयस्तमसः परः कूटस्थः सर्वसंश्लिष्टो वाङ्मनोगोचरातिकः संकर्षणः सर्वहरः कालः सर्वभयङ्करः अनुल्लङ्घ्यश्चित्रगतिः महारुद्रो दुरासदः मूलप्रकृतिरानन्दः प्रद्युम्नो विश्वमोहनः महामायो विश्वबीजं परशक्तिः सुखैकभूः सर्वकाम्यो अनन्तलीलः सर्वभूतवशङ्करः अनिरुद्धः सर्वजीवो हृषीकेशो मनःपतिः निरुपाधिप्रियो हंसो अक्षरः सर्वनियोजकः ब्रह्मप्राणेश्वरः सर्वभूतभृद्देहनायकः क्षेत्रज्ञः प्रकृतिस्वामी पुरुषो विश्वसूत्रधृक् अन्तर्यामी त्रिधामा अन्तःसाक्षी निर्गुण ईश्वरः योगिगम्यः पद्मनाभः शेषशायी श्रियः पतिः श्रीशिवोपास्य पादाब्जो नित्यश्रीः श्रीनिकेतनः नित्यवक्षस्थलस्तश्रीः श्रीनिधिः श्रीधरो हरिः वश्यश्रीर्निश्चलश्रीदो विष्णुः क्षीराब्धिमन्दिरः कौस्तुभोद्भासितोरस्को माधवो जगदार्तिः श्रीवत्सवक्षा निस्सीमकल्याणगुणभाजनम् पीताम्बरो जगन्नाथो जगत्त्राता जगत्पिता जगद्बन्धुः जगत्स्रष्टा जगद्दाता जगन्निधिः जगदेकस्फुरद्वीर्यो नाहं वादी जगन्मयः सर्वाश्चर्यमयः सर्वसिद्धार्थः सर्वरञ्जितः सर्वामोघोद्यमो ब्रह्मरुद्राद्युत्कृष्टचेतनः शम्भोः पितामहो ब्रह्मपिता शक्राध्यधीश्वरः सर्वदेवप्रियः सर्वदेवमूर्तिरनुत्तमः सर्वदेवैकशरणं सर्वदेवैकदेवता यज्ञभुग्यज्ञफलदो यज्ञेशो यज्ञभावनः यज्ञत्राता यज्ञपुमान् वनमाली द्विजप्रियः द्विजैकमानदो विप्रकुलदेवोऽसुरान्तकः सर्वदुष्टान्तकृत् सर्वसज्जनानन्यपालकः सप्तलोकैकझठरः सप्तलोकैकमण्डनः सृष्टिस्थित्यन्तकृच्चक्री शार्ङ्गधन्वा गदाधरः शङ्खबृन्नन्दकी पद्मपाणिर्गरुडवाहनः अनिर्देश्यवपुः सर्वपूज्यः त्रैलोक्यपावनः अनन्तकीर्तिः निस्सीमपौरुषः सर्वमङ्गलः सूर्यकोटिप्रतीकाशो यमकोटिदुरासदः कन्दर्पकोटिलावण्यो दुर्गाकोट्यरिमर्दनः समुद्रकोटिगम्भीरः तीर्थकोटिसमाह्वयः ब्रह्मकोटिजगत्स्रष्टा वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शम्भुकोटिमहेश्वरः कुबेरकोटिलक्ष्मीवान् शक्रकोटिविलासवान् हिमवत्कोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो यज्ञकोटिसमार्चनः सुधाकोटिस्वास्थ्यहेतुः कामदुःकोटिकामदः ब्रह्मविद्याकोटिरूपः शिपिविष्टः शुचिश्रवाः विश्वम्भरस्तीर्थपादः पुण्यश्रवणकीर्तनः आदिदेवो जगज्जैत्रो मुकुन्दः कालनेमिः वैकुण्ठोऽनन्तमाहात्म्यो महायोगेश्वरोत्सवः नित्यतृप्तोलसद्भावो निःशङ्को नरकान्तकः दीनानाथैकशरणं विश्वैकव्यसनापहः जगत्कृपाक्षमो नित्यं कृपालुः सज्जनाश्रयः योगेश्वरः सदोदीर्णो
वृद्धिक्षयविवर्जितः अधोक्षजो विश्वरेताः प्रजापतिशताधिपः शक्रब्रह्मार्चितपदः शम्भुब्रह्मोर्ध्वदामगः सूर्यसोमेक्षणो विश्वभोक्ता सर्वस्य पारगः जगत्सेतुः धर्मसेतुधरो विश्वधुरन्धरः निर्ममोऽखिललोकेशो निस्सङ्गोऽद्भुतभोगवान् वश्यमायो वश्यविश्वो विश्वक्सेनः सुरोत्तमः सर्वश्रेयः पतिर्दिव्यो अनर्घ्यभूषणभूषितः सर्वलक्षणलक्षण्यः सर्वदैत्येन्द्रदर्पः समस्तदेव सर्वस्वं सर्वदैवतनायकः समस्तदेवकवचं सर्वदेवशिरोमणिः समस्तदेवतादुर्गः प्रपन्नाशनिपञ्जरः समस्तभयहृन्नामा भगवान् विष्टरश्रवाः विभुः सर्वहितोदर्को हतारिः स्वर्गतिप्रदः सर्वदैवतजीवेशो ब्राह्मणादिनियोजकः ब्रह्मशम्भुपरार्धायुः ब्रह्मज्येष्ठः शिशुस्वराट् विराट्भक्तपराधीनः स्तुत्यः स्तोत्रार्थसाधकः परार्थकर्ता कृत्यज्ञः स्वार्थकृत्यसदोज्झितः सदानन्दः सदा भद्रः सदा शान्तः सदा शिवः सदा प्रियः सदा तुष्टः सदा पुष्टः सदार्चितः सदा पूतः पावनाग्न्यो वेदगुह्यो वृषाकपिः सहस्रनामा त्रियुगः चतुर्मूर्तिश्चतुर्भुजः भूतभव्यभवन्नाथो महापुरुषपूर्वजः नारायणो मञ्जुकेशः सर्वयोगविनिःसृतः वेदसारो यज्ञसारः सामसारस्तपोनिधिः साध्यश्रेष्ठः पुराणर्षिः निष्ठा शान्तिः परायणम् शिवस्त्रिशूलविध्वंसी श्रीकण्ठैकवरप्रदः नरः कृष्णो हरिः धर्मनन्दनो धर्मजीवनः आदिकर्ता सर्वसत्यः सर्वस्त्रीरत्नदर्पः त्रिकालजितकन्दर्प उर्वशी शृङ्मुनीश्वरः आद्यः कविर्हयग्रीवः सर्ववागीश्वरेश्वरः सर्वदेवमयो ब्रह्मगुरुः वागीश्वरीपतिः अनन्तविद्याप्रभवो मूलाविद्याविनाशकः सार्वज्ञतो न मज्जाड्यनाशको मधुसूदनः अनेकमन्त्रकोटीशः शब्दब्रह्मैकपारगः आदिविद्वान् वेदकर्ता वेदात्मा श्रुतिसागरः ब्रह्मार्थवेदाहरणः सर्वविज्ञानजन्मभूः विद्याराजो ज्ञानमूर्तिः ज्ञानसिन्धुरखण्डधीः मत्स्यदेवो महाशृङ्गो जगद्बीजवहित्रदृक् लीलाव्याप्ताखिलाम्भोधिः ऋग्वेदादिप्रवर्तकः आदिकूर्मोऽखिलाधारस्तृणीकृतजगद्भरः अमरीकृतदेवौघः पीयूषोत्पत्तिकारणम् आत्माधारो धराधारो यज्ञाङ्गो धरणीधरः हिरण्याक्षहरः पृथ्वीपतिः श्राद्धादिकल्पकः समस्तपितृभीतिघ्नः समस्तपितृजीवनम् हव्यकव्यैकबुक् हव्यकव्यैकफलदायकः रोमान्तर्लीनजलधिः क्षोभिताशेषसागरः महावराहो यज्ञघ्नध्वंसको याज्ञिकाश्रयः श्रीनृसिंहो दिव्यसिंहः सर्वानिष्टार्थदुःखः एकवीरोद्भुतबलो यन्त्रमन्त्रैकभञ्जनः ब्रह्मादिदुस्सहज्योतिः युगान्ताग्न्यतिभीषणः कोटिवज्राधिकनको जगद्दुष्प्रेक्ष्यमूर्तिधृक्
मातृचक्रप्रमथनो महामातृगणेश्वरः अचिन्त्यामोघवीर्याढ्यः समस्तासुरघस्मरः हिरण्यकशिपुच्छेदी कालः सङ्कर्षणीपतिः कृतान्तवाहनः सद्यः समस्तभयनाशनः सर्वविघ्नान्तकः सर्वसिद्धिदः सर्वपूरकः समस्तपातकध्वंसी सिद्धिमन्त्रादिकाह्वयः भैरवेशो हरार्तिघ्नः कालकोटिदुरासदः दैत्यगर्भस्राविनामा स्फुटब्रह्माण्डगर्जितः स्मृतमात्राखिलत्राता अद्भुतरूपो महाहरिः नास्ति विष्णोः परं धाम नास्ति विष्णोः परं तपः नास्ति विष्णोः परो धर्मो नास्ति मन्त्रो ह्यवैष्णवः नास्ति विष्णोः परं सत्यं नास्ति विष्णोः परो जपः नास्ति विष्णोः परं ध्यानं नास्ति विष्णोः परा गतिः नास्ति विष्णोः परं धाम नास्ति विष्णोः परं तपः नास्ति विष्णोः परो धर्मो नास्ति मन्त्रो ह्यवैष्णवः नास्ति विष्णोः परं सत्यं नास्ति विष्णोः परो जपः नास्ति विष्णोः परं ध्यानं नास्ति विष्णोः परा गतिः किं तस्य बहुभिर्मन्त्रैः शास्त्रैः किं बहुविस्तरैः वाजपेयसहस्रैर्वा भक्तिर्यस्य जनार्दने सर्वतीर्थमयो विष्णुः सर्वशास्त्रमयः प्रभुः सर्वक्रतुमयो विष्णुः सत्यं सत्यं वदाम्यहम् आब्रह्मसार सर्वस्वं सर्वमेतन्मयोदितम् कामाद्यासक्तचित्तत्वात् किन्तु सर्वेश्वर प्रभो त्वन्मयत्वात् प्रमादाद्वा शक्नोमि पठितुं न चेत् विष्णोः सहस्रनामैतत् प्रत्यहं वृषभध्वज नाम्नैकेन तु येन स्यात् तत्फलं ब्रूहि मे प्रभो महादेव उवाच राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीमहापुराणे पाद्म उत्तरखण्डे पार्वतीमहादेवसंवादे विष्णोर्नाम सहस्रकं समाप्तम्।